બોલો સતગુરુ દેવ કી જય, બોલો મહાદેવ કી જય। सिद्धि बुद्धि सहिता श्रीमन महागणाधिपतये नमः। सवितुर्वरेण्यं भर्गो देवस्य धीमहि। ओम शिवाय नमः। ओम पशुपतये नमः। ओम महादेवाय नमः। ओम भवाय भवनाशाय महादेवाय धीमहि। उग्राय उग्रनाशाय महादेव पंचामृत पड़े वरविने च वरुदिने च नमः सुताय च। शिव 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 त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मोक्षयमामृतम्। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनाम्। भूर्भुवस्वः श्री महारुद्र सांब सदा शिवाय नमः। पक्वान् नैवेद्यं निवेदयामि देवमुद्रां। शांति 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 शांति। जस्तनो द्वेष्टे तमेखां जम्मिदद्मः वनवस्तु रुद्रेभ्यो जन्तरिक्षे। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मोक्षयमामृतम्। त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनां मृत्योर्मोक्षयमामृतम्। किमुरूपादा उच्यते भवाय भवनाशाय महादेवाय धीमहि। उग्राय उग्रनाशाय शर्वाय शशिमो। देवानि सुगन्धि तेल चरावियो तैलानि च सुगन्धीनि द्रव्याणि विविधानि च। हमारी પાસે તો સામાન્ય ધૂપ છે પ્રભુ, કોઈ વિશેષ દિવ્ય શિવાય નમઃ ધૂપમ સમર્પયામિ। દીવડા ભગવાનને પ્રગટાવો, ભગવાનની સામે દીપમાળા પ્રગટાવો પ્રભુ।
અત્યારે બીજા પ્રહરનો નિશિથ કાળ ચાલી રહ્યો છે. 12:30 થી 1:15 નો સમય એટલે મહાનિશિથ કાળ, પવિત્ર સમય છે. અત્યંત યુવાનની સમય દીવડો પ્રગટાવીને આપણે થોડા ભગવાનની અંદર અંતર્મુખ થઈ જઈએ, બધા શાંત થઈ જાઓ. जय शंभो शिव जय शंकर जय शंभो जय शंभो जय शंभो शिव गौरी शंकर जय घड़ी कष्ट कापो दया करी दर्शन शिवयापो तमे भक्तो ना दुख शुभ सौनो सदा करनारा सदाशिव देवताय नमः हृदये शिवलिंगं देवगणार्चितसेवितलिंगं भावे भक्तिभिः जीवो मारो सुगंधी जीवन बनावो जे गुणों में आपका गुणों महादेव हर हर महादेव जय भोलानाथ जय भोलानाथ जय भोलानाथ जय भोलानाथ जय भोलानाथ ओम नमः पार्वती
હર